नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां समेषां स्वागतम् अस्ति। विगते पाठे कृपु सामर्थ्य इति धातोः लिटि लकारे रूपाणि उक्तानि। ततः अनन्तरं लुट् लकारम् आरभ्य अन्येषु सर्वेषु लकारेषु रूपाणि वक्तव्यानि। तत्र प्रथमं लिटि लकारे रूपसाधनिका प्रसंगे सूत्रद्वयम् उपन्यस्यते ग्रंथकारेण। प्रथमं सूत्रम् अस्ति लुटि च क्लृपः, द्वितीयम् अस्ति तासि च क्लृपः। प्रथमम् अनयोः सूत्रयोः अर्थो विधेय व्याख्या कार्या। तत्रापि प्रथमम् उपन्यस्तस्य लुटि च क्लृपः इति सूत्रस्य अर्थः क्रियते। सूत्रे त्रीणि पदानि सन्ति। लुटि इति सप्तम्येकवचनं, च इति अव्ययम्, क्लृपः इति पंचम्येकवचनम्। अत्र अनुवर्तनीयानि पदानि सन्ति। लुटि च इति सूत्रे च शब्दबलात् वृद्भ्यः स्यसनोः इति सूत्रात् स्यसनोः इति पदम्। किंच शेषात् कर्तरि परस्मैपदम् इति सूत्रात् परस्मैपदम् इति पदम्, वाक्यशः इति सूत्रात् वा इति पदम्। एवं च त्रीणि पदानि सूत्रे वर्तन्ते, त्रीणि पदानि अनुवर्तितानि सन्ति। षण्णाम् येषां पदानां वाक्यं जायते। किं वाक्यं जायते? लुटि स्यसनोश्च क्लृपेः परस्मैपदं वा स्यात्। कृपु सामर्थ्य इति धातुः अनुदात्तेत वर्तते। नित्यम् आत्मनेपदं प्राप्तम् अस्ति। तद् बाधित्वा लुटि लकारे कृप धातोः परस्य लुटः लकारस्य स्थाने विकल्पेन परस्मैपदं विधीयते अनेन सूत्रेण। लुटि लकारे अपि भवति विकल्पेन परस्मैपदम् एवं स्य प्रत्यय विषये। लृटि लकारे लृङि लकारे च विकल्पेन भवति तथा लुङि लकारे तु द्योद्भ्यो लुङि सूत्रेण परस्मैपदं विकल्पेन भवति। एवं च चतुर्षु लकारेषु विकल्पेन परस्मैपदं भवति। लुटि लृटि लृङि त्रिषु लकारेषु अनेन सूत्रेण लुटि च क्लृपः इत्यनेन। लुङि लकारे तु द्योद्भ्यो लुङि इति सूत्रेण। एवं च लुटि लकारे लुटः स्थाने आत्मनेपदं नित्यं बाधित्वा विकल्पेन अनेन सूत्रेण परस्मैपदं भविष्यति। तत्र च परस्मैपदे अपि लुटि लकारे यः तासिः प्रत्ययो भवति तस्य वलाद्यार्धातुकत्वात् प्राप्तं नित्यम् इडागमं बाधित्वा धातोः ऊदित्वात् स्वरति सूति सूयति धूयूदितो व इति सूत्रेण विकल्पेन इडागमः प्राप्तः। तस्य विकल्पेन प्राप्तस्यापि इडागमस्य निषेधार्थम् इदं सूत्रम् अस्ति। तासि च क्लृपः। यथा न वृद्भ्यश्चतुर्भ्यः इति सूत्रेण वृतादिभ्यः चतुर्भ्यः धातुभ्यः परस्य स्यस्य
इड निषेधो भवति तथैव अनेन सूत्रेण सकारादेः आर्धधातुकस्यापि सहैव तासेरपि इड विकल्पो विधास्यते। किम सूत्रमस्ति? तासि च क्लिपः। अत्रापि पूर्व सूत्रवत् त्रीणि पदानि सन्ति। तासि इति सप्तम एकवचनम, च इति अव्ययम, क्लिपः इति पंचम एकवचनम। अत्र अनुवर्तनीयानि पदानि सन्ति। से सिचि कृत चृत छ्रिद त्रिद धृतः इति सूत्रात् से इति पदम सप्तम एकवचनान्तम, आर्धधातुकस्य बलादेः इति सूत्रात् आर्धधातुकस्य इति षष्ठेकवचनान्तम, इट् इति प्रथमैकवचनान्तम, न वृद्भ्यश्चतुर्भ्यः इति सूत्रात् न इति पदम, किंच गमेरिट् परस्मैपदेषु इति सूत्रात् परस्मैपदेषु इति पदम सप्तमी बहुवचनान्तम। तत्र परस्मैपदेषु इत्यनेन आत्मने पदाभावो लक्ष्यते। आत्मने पदम च तङानयोः संज्ञा अस्ति, अतः तङानयोः अभावे इत्यर्थः कृतः। यथा न वृद्भ्यश्चतुर्भ्यः इति सूत्रे तथैव अत्रापि सूत्रे परस्मैपदेषु इत्यस्य अर्थो भविष्यति तङानयोः अभावे। तेन त्रिजादौ अपि इन निषेधः सेत्स्यति। तर्हि तासि च क्लिपः इति सूत्रस्य अर्थः जातः क्लिपेः परस्य। क्लिपः इत्यस्य पंचम्यन्ततया तस्माद्युत्युत्तरस्य इति परिभाषया परस्य इति अर्थो लभ्यते। क्लिपेः परस्य तासेः, तासि इत्यस्य अर्थः तासेः आर्धधातुकस्य इत्यनेन सह अन्वयात् सकारादेः आर्धधातुकस्य, तासेः आर्धधातुकस्य सकारादेश्च आर्धधातुकस्य, से इति सप्तम्यन्तं वर्णवाचकं, तत्र तदन्त विधिं बाधित्वा तदादि विधिर्भवति। अतः से इत्यस्य अर्थो भवति सकारादेः आर्धधातुकस्य इति विशेष्यम्। अतश्च तासेः अपि सकारादेः आर्धधातुकस्यापि इण निषेधो भवति अनेन सूत्रेण। कदा भवति? तङानयोः अभावे भवति। तंग विषये न भवति निषेधः, आनो विषये न भवति निषेधः। अन्यत्र परस्मैपदेषु किंच यस्य न आत्मनेपद संज्ञा न परस्मैपद संज्ञा तत्रापि सूत्रमिदं प्रवर्तते निषेधाय। एवंच लुटि लकारे तासेः बलाद्यार्धातुकत्वात् प्राप्तं नित्यम इडागमं बाधित्वा स्वरति सूति इति सूत्रेण यः इड विकल्पः प्राप्तः तस्य विकल्पस्यापि निषेधो भवति अनेन सूत्रेण परस्मैपदे। तासि च क्लिपः इति सूत्रेण। एवं च परस्मैपद पक्षे इडागमः सर्वथैव न भवति। इडागमा भावे किम रूपं भविष्यति? धातोः लुटि लुटः स्थाने प्रथम पुरुषैक वचने आत्मने पदे तादेशे प्राप्ते तम बाधित्वा लुटि च क्लिपः इत्यनेन विकल्पेन परस्मैपदे परस्मैपद पक्षे तिवादेशे शपं बाधित्वा तासि प्रत्यये तासः बलाद्यार्धातुकत्वात् नित्यम इडागमे प्राप्ते तम बाधित्वा स्वरति सूति इति विकल्पेन इडागमे प्राप्ते तस्यापि तासि च क्लिपः इत्यनेन निषेधे कृते धातोः उपधायाः ऋकारस्य गुणे रपरत्वे रेफस्य कृपो रोलः इति लकारादेशे रूपं सिद्ध्यति कल्
कल्पिता कल्पता कल्पता परस्मैपद पक्षे इडभावे रूपम सिद्ध्यति कल्पता। ती प्रत्ययस्य डादेशे डा प्रत्ययस्य डित्वात् तासः टेः आस भागस्य लोपे तत्र त अवशिष्यते डा प्रत्ययावयवः आकारः तत्र युज्यते एवं च धातोः गुणेर परत्वे रेफस्य लकारादेशे कल्प इति रूपं भवति तत्र ता इति प्रत्ययोगे कल्पता इति रूपं सिद्ध्यति। एवं च परस्मैपद पक्षे रूपाणि भवन्ति कल्पता कल्पतारौ कल्पतारः कल्पतासि कल्पतास्थः कल्पतास्थ कल्पतास्मि कल्पतास्वः कल्पतास्मः। एतानि रूपाणि परस्मैपदे। परस्मैपदं तु विकल्पेन भवति पक्षे आत्मनेपदम् अपि भवति। आत्मनेपदे उदित्वात् इट विकल्पेन भवति। अयम् इण निषेधस्तु आत्मनेपदे नास्ति तङ्गानयोः अभावे अस्ति। अतः आत्मनेपदे स्वरति सूत इति सूत्रेण इट विकल्पेन भवति। अतः इडागम पक्षे एकं रूपम् इडागमाभावे द्वितीयं रूपम् एवं च द्विविधं रूपम् आत्मनेपदे भवति द्विविधं रूपं भवति। तत्र इडागम पक्षे कानि रूपाणि कल्पिता कल्पितारौ कल्पितारः कल्पितासे कल्पितासाथे कल्पिताद्वे कल्पिताहे कल्पितास्महे कल्पितास्महे। इडभावे रूपाणि कल्पता कल्पतारौ कल्पतारः। एतानि रूपाणि परस्मैपदे अपि आत्मनेपदे अपि समानानि भवन्ति। प्रथम पुरुषे त्रिषु वचनेषु समानानि रूपाणि भवन्ति। अग्रे रूपभेदो भविष्यति। परस्मैपदे भवति कल्पतासि आत्मनेपदे भविष्यति कल्पतासे। अग्रे कल्पतासाथे कल्पताद्वे कल्पताहे कल्पतास्महे कल्पतास्महे। एवं च त्रिविधानि रूपाणि लुटि लकारे जातानि तथैव त्रिविधानि रूपाणि लिटि लकारे स्यौ प्रत्ययेपि भविष्यन्ति। तत्रापि लुटि च क्लिपः इति सूत्रेण विकल्पेन परस्मैपदं भविष्यति। परस्मैपद पक्षे तासि च क्लिपः इति सूत्रेण इण निषेधो भविष्यति। अतः परस्मैपदे इडागम रहितम् एकविधं रूपम् आत्मनेपदे तु उदित्वात् इड विकल्पेन भविष्यति। अतः आत्मनेपदे द्विविधं रूपम्। प्रथमं परस्मैपदे रूपं वक्तव्यं किं भवति कल्प्स्यति कल्प्स्यतः कल्प्स्यन्ति कल्प्स्यसि कल्प्स्यथः कल्प्स्यथ कल्प्स्यामि कल्प्स्यावः कल्प्स्यामः। आत्मनेपदे इडागम पक्षे कल्पिष्यते कल्पिष्येते कल्पिष्यन्ते कल्पिष्यसे कल्पिष्येते कल्पिष्यद्वे कल्पिष्ये कल्पिष्यावहे कल्पिष्यामहे। इडागमा भाव पक्षे कल्प्स्यते कल्प्स्येते कल्प्स्यन्ते कल्प्स्यसे कल्प्स्येते कल्प्स्यद्वे कल्प्स्ये कल्प्स्यावहे कल्प्स्यामहे। एवं च लुटि अपि त्रिविधानि रूपाणि लिटि अपि त्रिविधानि रूपाणि। अग्रे लोटि तत्र तु एकविधम् एव रूपम् यथा लटि तथा लोटि कल्पतां कल्पेतां कल्पतां कल्पस्व कल्पेतां कल्पध्वं कल्पै कल्पावहै कल्पावहै। एवमेव लङि अकल्पत अकल्पेतां अकल्पन्त अकल्पथाः अकल्पेतां अकल्पध्वं अकल्पे अकल्पावहि अकल्पावहि। तथैव विधिलिङि कल्पेत कल्पेयातां कल्पेरन् कल्पेथाः कल्पेयातां कल्पेध्वं कल्पेय कल्पेवहि कल्पेमहि। आशीर्लिङि अत्र परस्मैपदं तु नास्ति किन्तु आत्मनेपदे
इड विकल्पेन भवति उदित्वात् अतः द्विविधम रूपम भविष्यति। प्रथमम इडागम पक्षे गुणेर प्रत्वे रेफस्य लेफादेशे रूपाणि भवन्ति। कल्पिशिष्ट कल्पिशीयास्तां कल्पिशीरन् कल्पिशीष्ठाः कल्पिशीयास्थां कल्पिशीध्वं कल्पिशीय कल्पिशीवहि कल्पिशीमहि। इडभावे क्लिप सी स त इत्यत्र सीयुटः यकारस्य लोपो व्योर्बलीति लोपे क्लिप सी स त इत्यत्र धातोः उपधायाः हृदिकारस्य पुगन्त लघुपद गुणः प्राप्तः। तन्निषेधार्थं प्रत्ययस्य कित्वं विधीयते। कित्व विधानार्थं सूत्रमस्ति। किम किम सूत्रमस्ति स्मर्यते? कित्वार्थं यत् सूत्रं तत् स्मर्यते। लिंग सिचावात्मने पदेषु एवं सम्यक् अर्थः कः अस्ति तस्य सूत्रस्य? इक् समीपात् धलः परौ झलादि लिंग आत्मने पद परः सिच्च इत्येतौ कितौ स्तः। कः किद् भवति? झलादि ही यः लिंग सः किद् भवति? झलादि ही यः आत्मने पद परः सिच् सोऽपि किद् भवति? कुत्र भवति? यत्र धातौ इक् वर्तते ततः परः तत्समीपवर्ती कः वर्तते? हल वर्तते। इक् समीपात् हलः तस्मात् हलः परस्य धात्ववयवो यो हल। कीदृशो हल? इक् समीपवर्ती हल तस्मात् हलः परौ यौ झलादि झलादि इति द्वयोः विशेषणम्। अतः झलादि इति दीर्घेकारान्तं पदं प्रयुज्यते। कौ तौ झलादि एकः लिंग झलादि लिंग अपरः आत्मने पद परः सिच् सोऽपि झलादि चेत् इडागमा भावे झलादि भवति आत्मने पदे लिंग अपि यतो हि लिंगः स्युडागमो भवति। स्युडागम विशिष्टः यः लिंग स झलादि भवति इडभावे। इट पक्षे तो झलादिर् न भवति इडागमे तो अजादि भवति इकारादि भवति। अतः इडागम पक्षे कित्वं न जायते। तत्र तु गुणः रप्रत्वं लकारादेशः कल्पिशिष्ट इति रूपम्। इडभावे लिंग झलादिर्भवति सकारः झल अस्ति स्युडागम विशिष्टः लिंग सकारादिः अस्ति अतः झलादिः भवति। झलादित्वात् तस्य लिंगः कित् संज्ञा भवति। कित्वात् किङ् इति च इति गुणनिषेधो भवति। अतः गुणनिषेधाभावे रूपं भवति किं? क्लिप्सिष्ठ। तद्रूपम् अपि लिखितम् अस्ति। रूपाणि कानिचित् लिखितानि सन्ति यथा लुटि लकारे कल्पतासि परस्मैपदे इडभावं सूचयति। कल्पतास्थः इदमपि परस्मैपदे। कल्पितासे कल्पतासे आत्मनेपदे। कल्प्स्यति परस्मैपदे। कल्पिष्यते कल्प्स्यते आत्मनेपदे। तथैव आशीर्लिंगि कल्पिशिष्ट इडागम पक्षे क्लिप्सिष्ट इडागमा भावे। अतः इडागमा भावे रूपाणि भवन्ति आशीर्लिंगि क्लिप्सिष्ट क्लिप्सियास्तां क्लिप्सिरन् क्लिप्सिष्ठाः क्लिप्सियास्थां क्लिप्सिध्वं क्लिप्सिय क्लिप्सिवहि क्लिप्सिमहि।
लुङि लकारे पुनः त्रिविधानि रूपाणि भविष्यन्ति। यतो हि लुङि लकारे परस्मैपदं विकल्पेन भवति द्युद्भ्यो लुङि इति सूत्रेण। द्युतादिः वर्तते अयं कृपु सामर्थ्य इति धातुः। द्युतादित्वात् पुषादि द्युताद्य लृदितः परस्मैपदेषु इति सूत्रेण च्लेः अंगादेशो भविष्यति परस्मैपदे। अतः अंगादेशे कृते तस्य ङित्वात् गुणनिषेधोऽपि भवति किङ् च इति सूत्रेण। अतः परस्मैपदे रूपाणि भवन्ति अक्लृपत् अक्लृपताम् अक्लृपन् अक्लृपः अक्लृपतम् अक्लृपत अक्लृपम् अक्लृपाव अक्लृपाम। आत्मनेपदे इदागमो विकल्पे न भवति। इदागम पक्षे जलादित्वा भावात् सिचः कित् संज्ञा न भवति। उपधायाः गुणो भवति। ऋकारस्य गुणे रप्रत्वे रेफस्य लकारादेशे कानि रूपाणि भवन्ति। अकल्पिष्ट अकल्पिषाताम् अकल्पिषत अकल्पिष्ठाः अकल्पिषाताम् अकल्पिध्वम् अकल्पिषि अकल्पिष्वहि अकल्पिष्महि। इड भावे सिच जलादि भवति। जलादेः सिचः कित् संज्ञा भविष्यति। सिचावात्मने पदेषु इति सूत्रेण कित्वात् गुण निषेधो भविष्यति। प्रथम पुरुषैक वचने त प्रत्यये परे तकारस्य झल्त्वात् झलो झलि इति सिचः सकारस्य लोपो भविष्यति। यत्र झल्परः तत्र लोपः यत्र झल्परो नास्ति तत्र सकारस्य लोपो न भवति। एवं च इडभाव पक्षे रूपाणि भवन्ति कानि अक्लृप्त अक्लृप्साताम् अक्लृप्सत अक्लृप्थाः अक्लृप्साताम् अक्लृप्ध्वम् अक्लृप्सि अक्लृप्स्वहि अक्लृप्स्महि। लुङः लकारः अल्रिङः लकारः रूपाणि वक्तव्यानि न भवतु। अत्रैव विरामः। ओम शांति शांति।